कामाक्षि देव्यम्ब तवार्द्रदृष्ट्या मूकस्वयं ककविर्यथासीत् तथा कुरु त्वं परमेश जाये त्वत्पादमूले प्रणतं दयार्द्रे उत्तिष्ठोत्तिष्ठ वरदे उत्तिष्ठ जगदीश्वरे उत्तिष्ठ जगदाधारे त्रैलोक्यं मङ्गलं कुरु शृणोषि कश्चिद्ध्वनिरुत्थितोऽयं मृदङ्गभेरीपटहानकानां वेदध्वनिं शिक्षितभूसुराणां शृणोषि भद्रे कुरु सुप्रभातम् शृणोषि भद्रे ननु शङ्खघोषं वैताళिकानां मधुरं च गानं शृणोषि मातप्पिककुक्कुटानां ध्वनिं प्रभाते कुरु सुप्रभातम् मातर्निरीक्ष्य वदनं भगवान् शशाङ्को लज्जान्वितः स्वयमहो निलयं प्रविष्टः द्रष्टुं त्वदीयवदनं भगवान् दिनेशो ह्यायाति देवि सदनं कुरु सुप्रभातम् पश्याम्ब केचिद्धृतपूर्णकुम्भाः केचिद्दयार्द्रे धृतपुष्पमालाः काचिच्छुभाङ्ग्यो ननुवाद्यहस्ताः तिष्ठन्ति तेषां कुरु सुप्रभातम् भेरी मृदङ्गपणवानकवाद्यहस्ताः स्तोतुं महेशदयिते स्तुतिपाठकास्त्वा तिष्ठन्ति देवि समयं तव काङ्क्षमाणा ह्युत्तिष्ठ दिव्यशयनात् कुरु सुप्रभातम् मातर्निरीक्ष्य वदनं भगवान् त्वदीयं नैवोत्थितः शशिधिया शयितस्तवाङ्के सम्बोधयाशु गिरिजे विमलं प्रभातम् जातं महेशदयिते कुरु सुप्रभातम् अन्तश्चरन्त्यास्तव भूषणानां झल् झल् ध्वनिं नूपुरकङ्कणानां श्रुत्वा प्रभाते तव दर्शनार्थी द्वारि स्थितोऽहं कुरु सुप्रभातम् वाणी पुस्तकमम्बिके गिरिसुते पद्मानि पद्मासना रम्भा त्वं वरडम्बरं गिरिसुता गङ्गा च गङ्गाजलम् काळी ताळयुगं मृदङ्गयुगलं बृन्दा च नन्दा तथा नीला निर्मलदर्पणधृतवती तासां प्रभातं शुभम् उत्थाय देवि शयनात् भगवान् पुरारिः स्नातुं प्रयाति गिरिजे सुरलोकनद्यां नैको हि गन्तुमनघे रमते दयार्द्रे ह्युत्तिष्ठ देवि शयनात् कुरु सुप्रभातम् पश्याम्ब केचित् फलपुष्पहस्ताः केचित् पुराणानि पठन्ति मातः पठन्ति वेदान् भगवस्तवाग्रे तेषां जनानां कुरु सुप्रभातम् लावण्यशेवधिमवेक्ष्य चिरं त्वदीयं कन्दर्पदर्पदलनोऽपि वशङ्गतस्ते कामारिचुम्बितकपोलयुगं त्वदीयं द्रष्टुं स्थिताः वयमये कुरु सुप्रभातम् गाङ्गेयतोऽयमवगाह्य मुनीश्वरास्त्वां गङ्गाजलै स्नपयितुं बहवो घटा।